अथ 10मः सर्गः। ततः प्रत्युषसि प्राप्ते प्राप्तधर्मार्थनिश्चयः राक्षसाधिपतेर्वेश्म भीमकर्मा विभीषणः शैलाग्रचयसङ्काशम् शैलशृङ्गमिवोन्नतम् सुविभक्तमहाकक्षम् महाजनपरिग्रहम् मतिमद्भिर्महामात्रैरनुरक्तैरधिष्ठितम् राक्षसैराप्तपर्याप्तैः सर्वतः परिरक्षितम् मत्तमातङ्गनिःश्वासैर्व्याकुलीकृतमारुतम् शङ्खघोषमहाघोषम् तूर्यसम्बाधनादितम् प्रमदाजनसम्बाधम् प्रजल्पितमहापथम् तप्तकाञ्चननिर्यूहम् भूषणोत्तमभूषितम् गन्धर्वाणामिवावासमालयम् मरुतामिव रत्नसञ्चयसम्बाधम् भवनम् भोगिनामिव तम् महाभ्रमिवादित्यस्तेजो विस्तृतरश्मिवान् अग्रजस्यालयम् वीरः प्रविवेश महाद्युतिः पुण्यान् पुण्याः घोषांश्च वेदविद्भिरुदाहृतान् शुश्रावसु महातेजा भ्रातुर्विजयसंश्रितान् पूजितान् दधिपात्रैश्च सर्पिर्भिः सुमनोक्षतैः मन्त्रवेदविदो विप्रान् ददर्श स महाबलः स पूज्यमानो रक्षोभिर्दीप्यमानम् स्वतेजसा आसनस्थम् महाबाहुर्ववन्दे धनदानुजम् स राजदृष्टिसम्पन्नमासनम् हेमभूषितम् जगामसमुदाचारम् प्रयुज्याचारकोविदः स रावणम् महात्मानम् विजने मन्त्रिसन्निधौ उवाच हितमत्यर्थम् वचनम् हेतुनिश्चितम् प्रसाद्य भ्रातरम् ज्येष्ठम् सान्त्वेनोपस्थितक्रमः देशकालार्थसंवादि दृष्टलोकपरावरः यदा प्रभृति वैदेही सम्प्राप्तेह परन्तप तदा प्रभृति दृश्यन्ते निमित्तान्यशुभानि नः सस्फुलिङ्गः सधूमार्च्यः सधूमकलुषोदयः मन्त्रसन्धुक्षितोऽप्यग्निर्न सम्यगभिवर्धते अग्निष्टेष्वग्निशालासु तथा ब्रह्मस्थलेषु च सरीसृपाणि दृश्यन्ते हव्येषु च पिपीलिकाः गवाम् पयांसि स्कन्नानि विमदावरकुञ्जराः दीनमश्वाः प्रहेषन्ते नवग्रासाभिनन्दिनः खरोष्ट्राश्वतराराजन् भिन्नरोमाः स्रवन्ति च न स्वभावेव तिष्ठन्ते विधानैरपि चिन्तिताः वायसाः सङ्घषः क्रूरा व्याहरन्ति समन्ततः समवेताश्च दृश्यन्ते विमानाग्रेषु सङ्घषः गृध्राश्च परिलीयन्ते पुरीमुपरि पिण्डिताः उपपन्नाश्च सन्ध्ये द्वे व्याहरन्त्यशिवम् शिवाः क्रव्यादानाम् मृगाणाम् च पुरीद्वारेषु सङ्घषः श्रूयन्ते विपुलाघोषाः सविस्फूर्जितनिस्वनाः तदेवम् प्रस्तुते कार्ये प्रायश्चित्तमिदम् क्षमम् रोचये वीरवैदेही राघवाय प्रदीयताम् इदम् च यदि वा मोहाल्लोभाद्वा व्याहृतम् मया तत्रापि च महाराज न दोषम् कर्तुमर्हसि अयम् हि दोषः सर्वस्य जनस्यास्योपलक्ष्यते रक्षसाम् राक्षसीनाम् च पुरस्यान्तः पुरस्य च प्रापणे चास्य मन्त्रस्य निवृत्ताः सर्वमन्त्रिणः अवश्यम् च मया वाच्यम् यद्दृष्टमथवा श्रुतम् सम्प्रधार्य यथा न्यायम् तद्भवान् कर्तुमर्हति इति स्वमन्त्रिणाम् मध्ये भ्राता भ्रातरमूचिवान् रावणम् रक्षसाम् श्रेष्ठम् पथ्यमेतद्विभीषणः हितम् महार्थम् मृदुहेतुसंहितम् व्यतीतकालायति सम्प्रतिक्षमम् निशम्य तद्वाक्यमुपस्थितज्वरः प्रसङ्गवानुत्तरमेतदब्रवीत् भयम् न पश्यामि कुतश्चिदप्यहम् न राघवः प्राप्स्यति जातु मैथिलीम्
सुरैः सहेन्द्रैरपि सङ्गरे कथम् ममाग्रतस्थास्यति लक्ष्मणाग्रजः इत्येवमुक्त्वा सुरसैन्यनाशनो महाबलः संयति चण्डविक्रमः दशाननो भ्रातरमाप्तवादिनम् विसर्जयामास तदा विभीषणम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 10मः सर्गः।